नित्यात्मा। एतत् समाप्तं खलु केचित् पुनः लक्षणकर्णशालीन बुद्धयो ध्वनेस्तत्त्वं गिरामगोचरं सहृदय संवेद्यमेव समाख्यातवन्तः। तेन एवं विधासु विमतिषु स्थितासु सहृदयमनःप्रीतये तत्स्वरूपं ब्रूमः। केचन मन्दबुद्धयः लक्षणनिर्माणे मन्दबुद्धयः ध्वनेः तत्त्वं गिराम अगोचरं समाख्यातवन्तः। ध्वनेः स्वरूपं वाग्गोचरं नास्ति, अर्थात् वाचा लक्षणेन निरूपयितुम् अशक्यम् इति समाख्यातवन्तः उक्तवन्तः। किन्तु तत् सहृदयसंवेद्यमेव, सहृदयेन एव ज्ञायते, अन्यथा तस्य ज्ञानं न भवति। लक्षणादिद्वारा तस्य ज्ञापनमपि न शक्यम्। अर्थात् ते ध्वनि अस्तित्ववादिनः एव। ध्वनिः नास्ति इति तेषां मतं नास्ति, किन्तु लक्षणेन वक्तुं न शक्यम्। ध्वनिस्वरूपप्रतिपादकः ग्रन्थः ध्वन्यालोकः विरचितः अस्ति खलु, सः ग्रन्थः कर्तुं न शक्यः इति तेषाम् आशयः। इदानीं वदति एवं विधासु तेन कारणेन एवं विधासु विमतिषु एवं विधासु विमतिषु स्थितासु सहृदयमनःप्रीतये तत्स्वरूपं ब्रूमः। विमतिः नाम विप्रतिपत्तिः, अभिप्रायभेदः, भिन्नाभिप्रायः विमतिः। विमतयः तिस्रः उत्पन्नाः। ध्वनिः अस्ति तत्स्वरूपं ध्वन्यालोकग्रन्थे ज्ञातुं शक्यम् यदा उक्तं तदा उक्तवन्तः ध्वनिः नास्ति इति केचित्, ध्वनिः भाक्तः लाक्षणिकः इति केचित्, ध्वनिः लक्षणेन प्रतिपादयितुं न शक्या इति केचित्। इति तिस्रः विप्रतिपत्तयः ध्वनिसिद्धान्तः। इदानीं किं वदति शालीनबुद्धयः इति। शालीनबुद्धयः अप्रगल्भमतयः इत्यर्थः। प्रगल्भः नाम समर्थः इत्यर्थः। अप्रगल्भः असमर्थबुद्धयः, अप्रगल्भमतयः इत्यर्थः। शालीनबुद्धयः लक्षणस्य करणे निर्माणे असमर्थबुद्धयः जनाः। एते च त्रयः उत्तरोत्तरं भव्यबुद्धयः। अभाववादिनः, भाक्तवादिनः, अनिरुपचनीयतावादिनः। एते त्रयः अपि उत्तरोत्तरं भव्यबुद्धयः। उत्तरोत्तरं किञ्चित् उत्तमबुद्धियुक्ताः सन्ति। भव्या नाम उत्कृष्टा श्रेष्ठा, भव्या बुद्धिः येषां ते भव्यबुद्धयः। उत्तरोत्तरं भव्यबुद्धयः। ध्वनिः नास्ति इति ये कथयन्ति ते अत्यन्तम् अभव्यबुद्धयः। पुनः ध्वनिः भाक्तः इति ये कथयन्ति ते अभव्यबुद्धयः। नञ् तत्र स्वल्पार्थे। पुनः ध्वनिः अस्ति किन्तु वक्तुं न शक्यः इति ये कथयन्ति ते भव्यबुद्धयः। उत्तरोत्तरं भव्यबुद्धयः। तथापि सः उत्कृष्टः, तथापि सः उत्कृष्टः, तथापि सः उत्कृष्टः एव। सः ध्वनिः नास्ति इति कथनापेक्षया ध्वनिः अस्ति इति अङ्गीकारः किञ्चित् उत्कृष्टतरः भवति। सः भाक्तः इति उक्तवन्तः, अन्ये अनिर्वाच्यः इति उक्तवन्तः, किन्तु ध्वनेः अनुभवं प्राप्तवन्तः। सः वाच्यार्थात् भिन्नः कश्चिदस्ति, तेषां बुद्धिः किञ्चित् तीक्ष्णा अस्ति। एषः किमपि वदति प्राच्याः हि विपर्यस्ताः एव सर्वदा।
ये प्राच्याः सन्ति अर्थात् प्रथमे जनाः ये सन्ति अभाववादिनः ते सर्वथा विपर्यस्ताः सर्वथा विरुद्धाः एव सन्ति ध्वनिः नास्ति विरुद्धाः मध्यमास्तु तद्रूपं जानानाः अपि संदेहेन अपह्नुमते मध्यमाः ध्वनेः वाक्तत्वं ये प्रतिपादयन्ति ते तद्रूपं जानानाः अपि ध्वनेः स्वरूपं जानन्तोऽपि संदेहेन अपह्नुमते संदेहेन तत् हैड् कुर्वन्ति आच्छादयन्ति संदेहेन अपह्नुमते अपह्नुते अपह्नुमाते अपह्नुमते इति रूपं भवति अन्त्यास्तु अनपह्नुमानाः अपि लक्षयितुं न जानते अन्त्याः अनिर्वचनीयतावादिनः जानन्तः अपि न अनपह्नुमानाः ध्वनिः नास्ति इति न कथयन्ति ध्वनिः ध्वनेः रूपेण एव अस्ति ध्वनिः वाक्यादिरूपेण नास्ति ध्वनिः वाक्यादपि भिन्न एव अपह्नं तिरस्कारं न कुर्वन्ति अपह्नवः नाम तिरस्कारः इत्यपि अर्थः तिरस्कारं न कुर्वन्ति तथापि लक्षयितुं न जानते लक्षयितुं नैव जानन्ति लक्षयितुं नाम लक्षणेन प्रतिपादयितुं न जानन्ति इत्थमेव ध्वनेः स्वरूपम् इति वक्तुं न शक्नुवन्ति इति क्रमेण विपर्यास संदेह अज्ञानप्राधान्यम् एतेषाम् विपर्यासः नाम टोटली कन्फ्यूषन् विपर्यासः अत्यन्तं वैपरीत्यम् अन्यथाभावः तस्मात् ध्वनिः नास्ति इति उक्तवन्तः ससन्देहः विपर्यासः सन्देहः सन्देहः मध्यमानां भाक्तत्ववादिनां अज्ञानं अनिर्वचनीयता प्रतिपादकानां ध्वनेरनुभवः गृहीतः किन्तु लक्षणेन तत् कथं प्रतिपादनीयम् इति न जानन्ति तदज्ञानम् इति विपर्यासप्रधानाः सन्ति अभाववादिनः सन्देहप्रधानाः सन्ति भाक्तवादिनः अज्ञानप्रधानाः सन्ति अनिर्वचनीयतावादिनः तेन इति अस्ति तत्र तेन इति एकैकोऽपि अयं विप्रतिपत्तिरूपो वाक्यार्थः निरूपणे हेतुत्वं प्रतिपद्यते इति एकवचनम् एकैकोऽपि वाक्यार्थः ध्वनिः नास्ति इति अभाववादः ध्वनिः वाक्तः इति वाक्तवादः ध्वनिः वक्तुं न शक्यः इत्यनिर्वचनीयतावादः अयम् एकैकः वाक्यार्थः अपि ध्वनेः स्वरूपस्य प्रतिपादने हेतुत्वं गतः ध्वनिकारः ध्वनेः स्वरूपं प्रतिपादयितुम् उद्युक्तः हेतुः कः इति चेत् ध्वनिः नास्ति इति केचित् उक्तवन्तः ध्वनिः वाक्तः इति केचित् उक्तवन्तः ध्वनिः वक्तुं न शक्यः इति केचित् उक्तवन्तः एवं त्रयाणामपि पृथक् पृथक् समाधानं देयं तस्मात् पृथक् पृथक् रूपः प्रश्नः अत्र ध्वनेः स्वरूपस्य प्रतिपादने पृथक् पृथक्तया कारणत्वं प्राप्नोति पृथगेव तत् कारणम् एकैकोऽपि अयं विप्रतिपत्तिरूपो वाक्यार्थः विप्रतिपत्तिरूपः विमतिरूपः अभिप्रायभेदरूपः वाक्यार्थः ध्वनिः नास्ति इत्यभिप्रायः ध्वनिः अस्ति इत्यभिप्रायात् विरुद्धः ध्वनिः अस्ति इत्यभिप्रायात् विरुद्धः ध्वनिः वाक्तः इति वादः
ध्वनिः अस्ति इति वाक्यस्य विरुद्धः अस्ति, ध्वनिः वक्तुं न शक्यः इति। विप्रतिपत्तिरूपः एकैकः अपि वाक्यार्थः पृथक् पृथगेव कारणत्वं प्राप्नोति इति वचनं तेन ब्रूमत् सहृदयमनःप्रीतये तत्स्वरूपम् इत्यस्ति। तैः इति न उक्तं, तेन इति पृथक् पृथक् ग्रहणं करोति इत्यर्थः। एवं विधासु विमतिषु इति निर्धारणे सप्तमी, निर्धारणसप्तमी इत्यस्ति। आसु मध्ये एकोऽपि यो विमतिप्रकारः तेन एव हेतुना तत्स्वरूपं ब्रूमः इति ध्वनिस्वरूपम् अभिधेयम्। ब्रूमः इति तावदेव। विप्रतिपत्तिषु अत्र मध्ये एकः अपि विमतिप्रकारः, विमतिप्रकारः पूर्वपक्षप्रकारः भेदः, पूर्वपक्षभेदः पृथक् पृथक् अस्ति, तेन हेतुना तत्स्वरूपं ब्रूमः। ध्वनेः स्वरूपम् अभिधेयमस्ति अत्र ग्रन्थे। अभिधानाभिधेयलक्षणो लक्षणो ध्वनिशास्त्रयोः वक्तृश्रोत्र व्युत्पादकभावः सम्बन्धः। विमति निवृत्त्या तत्स्वरूपज्ञानं प्रयोजनं शास्त्रप्रयोजनयोः साध्यसाधनभावः सम्बन्धः इत्युक्तम्। सत्यं पूर्वम् उक्तम्, अस्मिन् ग्रन्थे ध्वनेः स्वरूपम् अभिधेयम् अस्ति, विषयः इत्यर्थः। अभिधेयम् विषयः अत्र ग्रन्थे वक्तव्यः। पुनः ध्वनिशास्त्रयोः अभिधानाभिधेयलक्षणः सम्बन्धः। ध्वनिः पुनः एतत् शास्त्रं साहित्यशास्त्रम्, एतयोः अभिधानाभिधेयलक्षणः सम्बन्धः। पुनः वक्तृश्रोत्रोः व्युत्पाद्यव्युत्पादकभावः सम्बन्धः। वक्ता श्रोता इत्यनयोर्मध्ये व्युत्पाद्यव्युत्पादकभावसम्बन्धः। श्रोतारः व्युत्पाद्याः, व्युत्पत्तिं प्राप्तुम् अराः। व्युत्पादकः व्युत्पत्तिकारयिता वक्ता। वक्तृश्रोत्रोः व्युत्पाद्यव्युत्पादकभावसम्बन्धः। विमति निवृत्त्या तत्स्वरूपज्ञानं प्रयोजनम्। विमतिः विप्रतिपत्तिः विरोधोक्ति पूर्वपक्षः। पूर्वपक्षाभिप्रायस्य निवारणेन अपाकरणेन खण्डनेन ध्वनेः स्वरूपस्य ज्ञानं तत् प्रयोजनमस्मिन् ग्रन्थे। पुनः शास्त्रप्रयोजनयोः अपि साध्यसाधनभावः सम्बन्धः। शास्त्रं साधनं ज्ञानं साध्यं। शास्त्रं साधनं प्रयोजनं साध्यं। शास्त्रप्रयोजनयोः साध्यसाधनभावः सम्बन्धः। तत्र बहु वक्तव्यं किमपि नास्ति। इदानीं किं वदति, अतः श्रोतृगतप्रयोजनप्रयोजनप्रतिपादकं सहृदयमनःप्रीतये इति भागं व्याख्यातुमाह। अत्र बहु किमपि वदति। सत्यं प्रयोजनप्रयोजनम् इति उक्तं, तदेव वदति इदानीं श्रोतृगतप्रयोजनप्रयोजनप्रतिपादकम्।
श्रोत्रगत प्रयोजन प्रयोजन श्रोत्रगतं प्रयोजन पूर्वं ध्वनेः स्वरूपस्य ज्ञानं ध्वनेः स्वरूपस्य ज्ञानात् परम् आह्लादः भवति आह्लादः तत् प्रयोजनस्य प्रयोजनं ध्वनेः स्वरूपं ज्ञात्वापि किं फलं प्राप्नोति आनन्दं प्राप्नोति श्रोत्रगतप्रयोजनं यदस्ति तत् प्रयोजनं तत्प्रयोजनप्रतिपादकं सहृदयमनःप्रीतये इति भागं व्याख्यातुम् आह तस्य हि इति सत्यमत्र अस्ति तस्य हि इति पश्यामः तत् किम् अस्ति तस्य हि ध्वनेः स्वरूपं सकल सत्कवि काव्योपनिषद्भूतम् अतिरमणीयम् अणीयसीभिरपि चिरन्तन काव्यलक्षण विधायिनां बुद्धिभिः अनुन्मीलितपूर्वम् अथ च रामायण महाभारत प्रभृतिनि लक्ष्ये सर्वत्र प्रसिद्ध व्यवहारं लक्षयतां सहृदयानाम् आनन्दो मनसि लभतां प्रतिष्ठाम् इति प्रकाश्यते। एवं प्रथमकारिकायाः वृत्तिभागे व्याख्यानं समाप्तमस्ति। तस्य हि ध्वनेः तस्य एवं विप्रतिपत्तिभिः ग्रस्तस्य ध्वनेः स्वरूपं तत् सकल तत्कवि काव्योपनिषद्भूतं सकल तत्कवीनां काव्यस्य उपनिषद्भूता अर्थात् अत्यंत सारभूता इत्यर्थः। सारभूतः ध्वनिः उपनिषत् नाम सारभागः इत्यर्थः। अत्र सामान्यतः अर्थः अत्यंत सारभागः उपनिषत् उपनिषद्भूतम् अति रमणीयम् अत्यंत सुन्दरम् अणीयसीभिः अपि चिरंतन काव्यलक्षण विधायिनां बुद्धिभिः चिरंतन काव्यलक्षण विधायिनः प्राचीनाः लक्षणकाराः साहित्यलक्षणकाराः तेषाम् अणीयसीभिः अपि बुद्धिभिः सूक्ष्माभिः बुद्धिभिः अणीयसी बुद्धिः नाम सूक्ष्मा बुद्धिः सूक्ष्माभिः बुद्धिभिः अपि अनुन्मीलितपूर्वम् अनुद्घाटितपूर्वं पूर्वं ध्वनिः इत्थमस्ति ध्वनेः लक्षणम् इत्थमस्ति इति केनचिदपि न उद्घाटितमस्ति न उक्तमस्ति न प्रतिपादितम्। अथ च तथापि रामायणमहाभारतप्रभृतीनि लक्ष्ये सर्वत्र प्रसिद्धव्यवहारं लक्षयतां सहृदयानाम् आनन्दः मनसि लभतां प्रतिष्ठाम् इति प्रकाश्यते। अपि च किम् अस्ति रामायणमहाभारतप्रभृति लक्ष्यं लक्षणम् अलङ्कारशास्त्रं लक्ष्यं काव्यं काव्यमपि किं तत् रामायणमहाभारतप्रभृति। पश्यन्तु अत्र ध्वनिकारः महाभारतं काव्यम् इति स्वीकरोति। रामायणं तु काव्यात्मना बहु प्रसिद्धमेव अस्ति। महाभारतम् अस्माकं सम्प्रदाये इतिहासनाम्ना प्रसिद्धम्। इतिहासः इतिहासः अपि महाभारतं भवति किन्तु महाभारतस्य मूलस्वरूपं काव्यम्। तत् काव्यं करोमि इत्येव सः उक्तवान्। काव्यं मया कृतम् इति व्यासः एव उक्तवान्। पुनः तस्य अन्यान्यगुणवैशिष्ट्येन इतिहासः इति पञ्चमो वेदः इति कथयन्ति। पुनः भारतं पञ्चमो वेदः इतिहासः एवं नाना नीतिशास्त्रं धर्मशास्त्रं संहिता भारतसंहिता इत्यादि नाना शब्दैः तत् अन्यान्यवैशिष्ट्यमवलोक्य उच्यते। किन्तु मूलग्रन्थकर्तुः आशयः अस्ति तत् काव्यमस्ति। आनन्दवर्धनः अपि तत् काव्यमेव स्वीकरोति। पुनः ध्वन्यालोकग्रन्थे बहवः लक्ष्यश्लोकाः
महाभारततः स्वीकृताः दृश्यन्ते। एवम् सर्वत्र प्रसिद्ध व्यवहारं लक्षयतां सहृदयानाम् आनन्दः। सर्वत्र प्रसिद्ध व्यवहारः अस्ति, ध्वनेः या अस्ति अयं प्रसिद्धो व्यवहारः रामायण महाभारत प्रभृति काव्येषु। अर्थात् ध्वनिः सर्वैः काव्ये उच्यते इत्यर्थः। ध्वन्यात्मकं काव्यं बहु प्रसिद्धं लोके। प्रसिद्ध व्यवहारं लक्षयतां पश्यतां सहृदयानां मनसि आनन्दः प्रतिष्ठां लभतां। मनसि आनन्दः प्रतिष्ठां स्थिरतां प्राप्नोतु इति कारणात् ध्वनेः स्वरूपं प्रकाश्यते। अर्थात् रामायण महाभारतादिषु प्रसिद्धतया ध्वनिः दृश्यते। या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रते भूतानि सा निशा पश्यतो मुनेः। इस श्लोकं पठामश्चेत् व्यञ्जना आवश्यकी, अन्यथा साकल्येन अर्थः वक्तुं न शक्यः। एवं महाभारत रामायणादि ग्रन्थम् अवलोकयामश्चेत् ध्वनिमार्गावलम्बनेन प्रसिद्धः व्यवहारः दृश्यते। तेन सहृदयानाम् आनन्दः चित्ते जायते, किन्तु ज्येष्ठाः महान्ताः पण्डिताः जीवने ते शर्धपि न धारयन्ति। तादृशाः विलक्षणाः साम्प्रदायिकाः जलपानमेवं न कुर्वन्ति, एवं तादृशाः सन्ति। जलपानमेवं क्रियते चेत् उच्छिष्टं भवति, कनेक्षन् भवति खलु मुखे, उच्छिष्टं भवति। तादृशाः बहु उन्नताः तेषां शिरः प्रायः शङ्करस्य पादं स्पृशति। किन्तु तादृशाः शास्त्रपण्डिताः षड्दर्शनविद्वांसः षड्दर्शनी सागरपारदृश्वानः तादृशाः कथयन्ति ध्वनिः नास्ति। तदा किं भवति, सहृदयानां मनसि आनन्दः प्रतिष्ठां न प्राप्यते। एकवारम् आनन्दः जायते अपगच्छति। विद्वन्मतम् अन्यद् भवति। तस्मात् इदानीं किं करोति, सहृदयानां मनसि आनन्दः प्रतिष्ठां लभताम् इति कारणात् ध्वनेः स्वरूपं प्रकाश्यते। सम्यक् उक्तवान्। एषः विवृणोति। इदानीम् एषः लोचनकालः किञ्चित् क्रीडां करोति। विनोदकालः इदानीं किञ्चित् क्रीडा। भोजनादिकं समाप्तं स्यादस्य किञ्चित् तस्य हि इति, तस्य हि ध्वनेः इत्यस्य वृत्तिभागे तस्य हि इत्यस्य कोऽपि प्रायः विमतिपदपतितस्य इत्यर्थः। विप्रतिपत्तिस्थाने स्थितस्य ध्वनेः ध्वनेः स्वरूपं लक्षयतां, बहुविलक्षणमस्ति। ध्वनेः स्वरूपं लक्षयतां सम्बन्धिनि मनसि आनन्दः निर्वृत्यात्मा चमत्कारापरपर्यायः। ध्वनेः स्वरूपं लक्षयतां सहृदयानां सम्बन्धिनि मनसि आनन्दः कीदृश, निर्वृत्यात्मा। आनन्दस्य स्वरूपं निर्वृतिः। निर्वृतिः चित्तविश्रान्तिजन्यं सुखम्। निर्वृतिः इत्युक्ते चित्तविश्रान्तिजन्यं सुखम्। आनन्दः यस्मिन् क्षणे अनुभूयते तस्मिन् क्षणे चित्रं विरमति एव। चित्तविश्रान्तिं विना
आनन्दस्पर्शः न भवति। विषयानन्दो वा भवतु यत्कश्चित् भवतु, आनन्दः जायते, क्षणम् आनन्दः जायते चेत् क्षणं स्वरूपाभासः वैषयिकः जायमानः अस्ति। वैषयिकः स्वस्वरूपाभासः एव। वैषयिके स्वस्वरूपाभासे क्षणं मग्नता लग्नता नास्ति चेत् सुखमेव न अनुभूयते। तस्मात् तस्मिन् क्षणे चित्त विश्रान्तिः भवेत्। चित्त विश्रान्तेः सिद्धान्तं बहु सम्यक् वर्णयति नाट्यशास्त्रव्याख्याने अयमेव। चित्तविश्रान्तिं विना आनन्दः न भवति। निर्वृत्यात्मा, निर्वृतिस्वरूपः, निर्वृतिः एव आत्मा स्वरूपं यस्य निर्वृत्यात्मा। काव्यप्रकाशकारस्य प्रथमकारिकायामेव अस्ति खलु, सद्यः पर निर्वृतये कान्तासंहितयोपदेशयुजे। सद्यः पर निर्वृति, निर्वृतिः सुखम् इति सामान्यतः तस्य मूलार्थः। आवरणभङ्गः यदा भवति, आवरणभङ्गात् परं जायमानं सुखं निर्वृतिः। अज्ञानावरणभङ्गः यदा भवति तदा रसानन्दः भवति। तस्मात् वृत्तिः नाम वर्णम् आवरणम्। वृत्तिः यदा न तिष्ठति निर्वृतिः इत्युच्यते, निर्वृत्युपसर्गः, तदा सुखमेव भवति। निर्वृत्यात्मा चमत्कारापरपर्यायः। चमत्कारः इत्यपि अस्य अन्यः पर्यायः। चमत्कारापरपर्यायः। वस्तुतः चमत्कार इति शब्दः अयं प्रतिभा, चमत्कारः, चमत्कृतिः इत्यादयः शब्दाः प्रत्यभिज्ञादर्शनसम्बन्धिनः शब्दाः। प्रत्यभिज्ञादर्शने शिवस्य शक्तिः माया इत्युच्यते। शक्तिः तस्याः शक्तेः काचित् अन्या शक्तिः अस्ति प्रतिभा। प्रतिभा नाम प्रकाशनसामर्थ्यं। दर्पणस्य यथा अस्ति तथा प्रकाशनसामर्थ्यं, स्फुरणम् इत्युच्यते। स्फूर्तिः इत्यादि नाना शब्दाः तत्र प्रयुक्ताः। अर्थात् जगतः सृष्टौ माया खलु कारणं। तत्र मायाया प्रतिबिम्बरूपेण जीवाः सन्ति इत्युच्यते। तत्र प्रतिबिम्बग्रहणे पूर्वं चमत्कारः, दर्पणवत् शैनिङ्ग् किञ्चित् आवश्यकं। शैनिङ्ग् प्रतिभा, मायास्था प्रतिभा इत्युच्यते। अथवा माया एव सा लक्ष्यते प्रतिभारूपे, तस्यैव चमत्कारः। चमत् नाम शैनिङ्ग् इत्यर्थः। यदा तत्र चमत्कारः शक्तौ लक्ष्यते तदा दृष्टिः भवति। तस्मात् प्रतिभा इत्युच्यते। अस्य ग्रन्थस्य अन्ते लोचनकारः एव कञ्चन श्लोकं विरचितवान्। अस्य ग्रन्थस्य अन्ते यद् उन्मीलनशक्त्यैव विश्वमुन्मीलति क्षणात् स्वात्मायतन विश्रान्तां तां वन्दे प्रतिभां शिवाम्। यदुन्मीलनशक्त्यैव विश्वमुन्मीलति क्षणात्, यस्याः उन्मीलन सामर्थ्यादेव विश्वमेव उन्मीलति, विश्वमेव उत्पन्नं भवति, तां स्वात्मायतन विश्रान्तां। स्वात्मायतनं नाम तस्य भगवानेव आश्रयः। स्वात्मायतने विश्रान्ता, आत्मनि विश्रान्ता शिवा प्रतिभा, शक्ति, शक्तिरूपिणी प्रतिभा। तां वन्दे प्रतिभां शिवाम्। कवीनां प्रतिभापि तथा एव भवति। कवेः प्रतिभायां यदा चमत्कारः जायते तदा नूतनार्थपरिकल्पनं तत्र उत्पद्यते।
एतदेव सः परमात्मनेपि अप्लै कृत्वा वदति। प्रत्यभिज्ञासिद्धान्तः अपि तत् दृष्टव्यः। चमत्कारापरपर्याया इति लिखति। चमत्कारः एव सुखरूपी। प्रतिष्ठां परैः विपर्यासादि उपहतैः अनुन्मूल्यमानत्वेन स्थेमानं लभताम्। परे ये पूर्वपक्षिणः सन्ति अन्ये परैः अन्यैः विपर्यासादि उपहतैः वैपरीत्य ग्रहणादि आहतैः गूढाः इत्यर्थः। अन्यथा ग्रहणादि द्वारा उपहता तादृशैः अनुन्मूल्यमानत्वेन तैः उन्मूलनम् उत्पादनं निष्कासनं यथा न शक्यं तथा स्थेमानं स्थैर्यं लभताम्। प्रतिष्ठा नाम स्थेमा। स्थेमा इत्यपि शब्दः स्थेमं शब्दात् स्थेमा स्थेमानो स्थेमानः स्थेमानं स्थेमानं प्राप्नोतु इति प्रयोजनं सम्पादयितुं तत्स्वरूपं प्रकाश्यते इति संगतिः। एवम् अस्य ग्रन्थस्य प्रयोजनं सम्पादयितुं तत्स्वरूपं ध्वनेः स्वरूपं प्रतिपादयति इति अत्र पदानां वाक्यानां सम्बन्धः कल्पनीयः इति वदति। प्रयोजनञ्च नाम इदानीं प्रयोजनं नाम किम्? प्रयोजनस्य लक्षणम् अत्र प्रयोजनलक्षणम् अन्यत्र नास्ति, अस्मिन् ग्रन्थे अत्र लभ्यते। प्रयोजनञ्च नाम तत्सम्पादकवस्तुप्रयोक्तृता प्राणतया एव तथा भवति। तत्सम्पादकवस्तुप्रयोक्तृता प्राणतया। प्रयोक्तृ नाम प्रयोजकम्। प्रयोजनस्य सम्पादकम् प्रयोजनस्य साधकं यद् वस्तु अस्ति तद्वस्तु एव प्रयोजकं प्रयोजनकारकं यथा भवति तत् तत्सम्पादक वस्तु प्रयोक्तृता प्राणतया। इदानीं रोगस्य निवारणार्थं मया औषधं सेवनीयम्। इदानीं रोगस्य वारणं प्रयोजनम्। रोगस्य वारणमेव प्रयोजनम्। इदानीम् औषधसेवनकर्मणि तत्प्रयोजनमेव किं करोति? मां तत्सेवनकर्मणि प्रयोजयति। तस्मात् तत्प्रयोजनभूतांशः एव प्रयोजकः। तत्प्रयोजनभूतांश तत्प्रयोजकः एव तत्र प्राणतया अस्ति, प्रधानतया अस्ति। रोगस्य वारणं कर्तव्यं, रोगवारणं प्रयोजनं, रोगवारणं फलं। तत्फलमेव किं करोति? माम् औषधसेवनकर्मणि प्रयोजयति। तस्मात् इदानीं किं प्रयोजकम् इति चेत् प्रयोजनमेव प्रयोजकम्। प्रयोजयति पुरुषम् इति तदेव प्रयोजनं प्रयोजकं भवति। सम्यक् उक्तम्। तत्सम्पादकवस्तुप्रयोक्तृता प्राणतया एव तथा भवति इति आशयेन प्रीतये तत्स्वरूपं ब्रूमः इति एकवाक्यतया व्याख्येयम्। हाँ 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 स्वप्राप्ति काल
सम्यक् तथैव भवति अत्र तदेव प्रयोजनम् अस्ति अस्ति सत्यं स्वप्राप्त्यर्थतया तदेव तात्पर्यमत्राप्य इति एकवाक्यतया व्याख्येयम् इति वदति अर्थात् समग्रश्लोकः एकवाक्यरूपेण स्वीकरणीयः इति वदति यतो हि प्रयोजनांशः वाक्यभागः यः अस्ति सः अपि वाक्याङ्गम् इति स्वीकरणीयम् इति अस्माकं सम्प्रदाये एव तथा रामः वनं गच्छति पितृवाक्यपरिपालनात् रामः वनं गच्छति विरामं कृत्वा पितृवाक्यपरिपालनात् इति हिन्दीजनाः तन्न सङ्गच्छते सर्वत्र ग्रन्थे तथा कुर्वन्ति एकवाक्यतया अनुसन्धेयमस्ति तेन भ्रूमत्सहृदयमनः प्रीतये तत्स्वरूपम् इत्युक्तवान् तत्स्वरूपशब्दं व्याचक्षाणः संक्षेपेण तत्पूर्वोदीरितविकल्पपञ्चकोद्धरणं सूचयति सकल इत्यादि तत्स्वरूपं ब्रूमः इति स्वरूपशब्दं व्याचक्षाणः स्वरूपशब्दं कथयन् संक्षेपेण किं करोति ग्रन्थकारः तत्पूर्वोदीरित विकल्पपञ्चकोद्धरणं सूचयति पूर्वम् उक्तं विकल्पपञ्चकम् अर्थात् ध्वनिः नास्ति इत्यभाववादः तत्र त्रयः विकल्पाः ध्वनिः वाक्तः इति एकः विकल्पः चतुर्थः ध्वनिरनिर्वचनीया इति पञ्चमः विकल्पः पञ्चविकल्पः विकल्पपञ्चकं सूचयति सकल इत्यादिना सकलशब्देन तत्कविशब्देन च प्रकारलेशे कस्मिंश्चित् इति निराकरोति सकलसत्कविकाव्योपनिषद्भूतम् इत्यस्ति सकलसत्कवि सकलशब्देन सत्कविशब्देन च प्रकारलेशे कस्मिंश्चित् इति निराकरोति कस्मिंश्चित् प्रकारलेशे ध्वनिः इति भवान् मा कथयतु इति ते उक्तवन्तः तन्निराकरणं सूचितमस्ति अत्र इत्यर्थः निराकरणं न कृतवान् सूच्यते तत्र ध्वन्यते तथा सूचितम् पुनः किं अतिरमणीयम् इति भाक्तात् व्यतिरेकमाह अतिरमणीयम् सकल तत्कवि काव्योपनिषद्भूतम् अतिरमणीयम् अणीयतीभिरपि बुद्धिभिः इति तत्र अस्ति अतिरमणीयम् इत्यस्ति तेन किं करोति तत् भाक्तं न भवति इति वदति भाक्तम् अतिरमणीयं न रमणीयम् इति कदाचित् भवितुमर्हति अतिरमणीयम् इति तु न भाक्तं दृष्ट्वा अहो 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 इति न कश्चित् वदति किन्तु ध्वनिम् अवगम्य अहो अहो इति उच्चारयति अत एव आश्चर्यो वक्ता कुशलोऽस्य ज्ञाता इत्यस्ति खलु आश्चर्यो अनुशिष्ट सत्यं तथा आश्चर्यं भवति एवमस्ति अर्थः व्यङ्ग्यार्थः यदा स्फुरति तदा तथा भवति किन्तु भाक्तमर्थं गृहीत्वा अहो अहो इति तु न वदति अतिरमणीयम् इत्यनेन वाक्तं निराकरोति न हि सिंहो वटुः गङ्गायां गोषः इत्यत्र रम्यता काचित्
रम्यता काचिद उपनिषद्भूत शब्देन तु अपूर्व समाख्या मात्रकरण इत्यादि निराकृतम्। सिंहो वटुः गंगायां घोषः इत्यत्र न काचित् रम्यते। उपनिषद्भूत शब्देन तु अपूर्व समाख्या मात्रकरणे किं सम्पादितं त्वया? नूतन नामकरण मात्रेण भवान् किं करोति शास्त्रे इति निराकृतम्। उपनिषद्भूतम् अत्यन्त सारभूतं काव्यस्य आत्मा ध्वनि इति यदुक्तम् उपनिषद्भूतम्। अणीयसीभिरत् इत्यादिना गुणालङ्कारानन्तर्भूतत्वं सूचयति सत्यम्। अणीयसीभिः अपि प्राचीनालङ्कारिक बुद्धिभिः अनुमीलितपूर्वम्। प्राचीनालङ्कारिकाः शब्दालङ्कारान् गुणालङ्कारान् शब्दालङ्कारान् अर्थालङ्कारान् शब्दगुण अर्थगुणांश्च उन्मीलितवन्तः उद्घाटितवन्तः, किन्तु ध्वनिं न उद्घाटितवन्तः। अणीयसीभिः सूक्ष्माभिः अपि प्राचीन आलङ्कारिक बुद्धिभिः एतस्य स्वरूपं न उन्मीलितं न उद्घाटितमस्ति। तर्हि किं जातम्? शक्यं सत्यं नास्ति। अणीयसीभिः बुद्धिभिः अपि अनुमीलितपूर्वं सूक्ष्माभिः बुद्धिभिः अपि ग्रहीतुम् अशक्यमासीत्। तर्हि तेषां दृष्ट्या सूक्ष्मबुद्धिः स्वीकृत्य सूक्ष्मबुद्ध्या शब्दालङ्कारान् अर्थालङ्कारान् शब्दगुणान् अर्थगुणांश्च अन्विष्टवन्तः। तावता एव सूक्ष्मबुद्धिः इति व्यवहारं कृतवन्तः। तद् गौरवबुद्ध्या ग्रन्थकारः उक्तवान्, तर्हि सूक्ष्मबुद्धिभिरपि न गृहीतम् इदं तत्स्वरूपम्। तेन किं भवति? गुणालङ्कार अनन्तर्भूतत्वं ध्वनेः उक्तं भवति सत्यम्। तो हि सूक्ष्मेक्षिकया तैः केवलं गुणाः अलङ्काराः आविष्कृताः, ध्वनिस्वरूपं न। अथ च इत्यादिना तत्समयान्तःपातिनः इत्यादि तत्सामयिकत्वं शङ्कितं तन्निरवकाशी करोति सत्यम्। तत्समयान्तःपातिनः कांश्चन सहृदयान् परिकल्प्य ध्वनिः इति नृत्यते। इदानीं स्वसिद्धान्तानुसारेण कांश्चन जनान् दृष्ट्वा ध्वनिः अस्ति इति प्रतिपादयन्तु इति पूर्वमेव सूच्यते। तदायां तैः ध्वनिः अस्ति अस्माभिः ज्ञायते दृष्टः अस्ति एवमुच्यते। तथापि सकलविद्वन्मनोग्राहितां नावलम्बते इति पूर्वमुक्तवान् आसीत्। तत् निराकरोति सम्प्रति तत्समयान्तःपातिनः इत्यादि पूर्वपक्षाक्षेपः अस्ति, तद्नास्ति। अथ च रामायण महाभारत प्रभृतिनि लक्ष्ये रामायण महाभारतादिषु इत्यनेन रामायण महाभारतादिषु इत्यनेन किं जातं? स्वयं परिकल्पिताः सहृदयाः ये सन्ति तान् स्वीकृत्य मया एतत् प्रतिपादनं न क्रियते इति सूचितं भवति। रामायण महाभारत प्रभृतिनि सत्यं रामायण महाभारत शब्देन आदिकवेः प्रभृति सर्वैः एव सूरिभिः अस्यादरः कृतः इति दर्शयति। सत्यं रामायण महाभारतादि काव्येषु प्रसिद्धो व्यवहारः अयं ध्वनिमार्गः। तस्मात् किं जातं? व्यासवाल्मीकिप्रभृतयः अपि ध्वनौ आदरं प्रदर्शितवन्तः, ध्वनिमार्गमवलम्ब्य काव्यं विरचितवन्तः। तर्हि ध्वनिमार्गे महत् गौरवमासीत्।
समसामयिकानां तत्सिद्धान्तिनः समसामयिका समानमनस्का समान समय शब्दस्य बहवः अर्थाः समयः नाम संकेतः सूचना इत्यर्थः समयः सिद्धान्तः इत्यर्थः तत् सम किमुक्तवान् तत् सत्यं सत्यं तत् सामयिकत्वं शङ्कितं यत् सामयिकत्वं शङ्कितं सामयिकत्वं नाम तत् सिद्धान्ते ये पतिताः सन्ति तद्भावः सामयिकत्वं सामयिकाः तत् समान सिद्धान्तिनः सत्यं सत्यं केवलं ध्वनिकारस्य ग्रुप् यदस्ति तत् सामयिकम् तत् यत् शङ्कितमासीत् पूर्वपक्षभिः तत् निरवकाशी करोति तस्य आस्पदमेव नास्ति इत्यत्र करोति निरवकाशी करोति रामायण महाभारत शब्देन आदिकवेः प्रभृति आदिकवितः आरभ्य सर्वैः एव सूरिभिः सर्वैः एव श्रेष्ठ विद्वत्कविभिः अस्य ध्वनेः आदरः कृतः इति दर्शयति लक्षयताम् इत्यनेन किं करोति वाचां स्थितम् अविषये इति परास्यति केचिद्वाचां स्थितम् विषये कारिकायामासीत् केचन ध्वनेः तत्त्वं वाचां विषये नास्ति इति उक्तवन्तः तत्परास्यति लक्ष्यते अनेन इति लक्षो लक्षणं बहुविलक्षणमस्ति कश्मीरदेशस्य पर्वतमार्गः इव अस्य लक्षणं लक्षो लक्षणं पश्यतु कथं प्रयासेन एवं किमर्थं न ज्ञायते मयापि न ज्ञातं लक्षो लक्षणं लक्षणेन निरूपयन्ति लक्षयन्ति तेषां लक्षणद्वारेण निरूपयताम् इत्यर्थः रामायण महाभारत प्रभृतीनि लक्ष्ये प्रसिद्धव्यवहारं लक्षयताम् लक्षयन् लक्षयन्तौ लक्षयन्तः लक्षयताम् इति षष्ठी अस्ति बहुवचनमस्ति एवं लक्षो लक्षणम् लक्षो लक्षणम् लक्षः इति शब्दस्य अर्थः लक्षणम् इति मन्तव्यम् तत् इदानीं लक्ष्येन लक्षणद्वारा इत्यर्थः लक्ष्येन निरूपयन्ति लक्षयन्ति तस्मात् लक्षयति नाम केवलं पश्यति इति वा सूचयति इति वा न अर्थः इत्यर्थः लक्षणद्वारा निरूपणम् इत्यर्थः तस्मात् तथा व्युत्पत्तिं दर्शयति लक्ष्यः घञ्प्रत्ययान्तः मन्तव्यः तत्रापि विवादाः सन्ति करणार्थे घञ्प्रत्ययः नास्ति अथापि भाष्यकारः कुत्रचित् करणार्थे घञ्प्रत्ययान्तशब्दं प्रयुक्तवान् इति कारणात् तद् भाष्यकार उच्चारणसामर्थ्येन एव तादृशप्रयोगः क्वचित् कर्तुं शक्यः व्याख्यानेषु तत् बहुत्र सर्वेषु व्याख्यानेषु प्रायः लक्ष्येण निरूपयति अस्ति सहृदयानाम् इति येषां काव्यानुशीलनाभ्यासवशात् विशदीभूते मनोमुकुरे वर्णनीय तन्मयीभवन योग्यता ते स्वहृदय संवादभाजः सहृदयानाम् सहृदयस्य लक्षणम् एतद् भवतां प्रथमवर्षे अपि आसीत् सहृदयलक्षणं यदस्ति सहृदयस्य लक्षणम् एतत्
येषां काव्यानुशीलनाभ्यास वशात्। काव्यानुशीलनं नाम काव्याभ्यासः, काव्यालोचनं, काव्यपरिशीलनं, काव्यानुसन्धानं। काव्यानुसन्धान अभ्यास वशात् मनो मुकुरः, मुकुरप्रायं मनः, दर्पणलक्षणं मनः स्वच्छीभूतं भवति। अभ्यासः क्रियते चेत् दर्पणं यथा एवं पुनः पुनः मार्जनं क्रियते चेत् स्वच्छः भवति, तद्वत् काव्यस्य पुनः पुनरभ्यासेन मनोमुकुरः स्वच्छी भवति। तादृशे मनोमुकुरे, मनोदर्पणे वर्णनीय तन्मयी भवन योग्यता, वर्णनीय विषयः यः अस्ति तन्मयी भवन, तादात्म्य भवन योग्यता येषाम् अस्ति ते स्वहृदय संवादभाजः भवति। स्वहृदये एव कविवर्णित पदार्थस्य संवादं सादृश्यं प्राप्नुवन्ति। अर्थात् कविः कञ्चन पदार्थं वर्णयति एव, यस्य मनः मनोदर्पणः काव्यानुसन्धान अभ्यासकाल दीर्घकालपर्यन्तं बहुवर्षं सः तथा प्राक्टिस् कृतवान्, तस्मात् तस्य चित्तं बहु शुद्धमस्ति। चित्तं दर्पणः एव। तदा किं करोति, कविवर्णितपदार्थः यः अस्ति तं सम्यक् गृह्णाति। दर्पणः स्वच्छः चेत् प्रतिबिम्बग्रहणं सम्यक् भवति। प्रतिबिम्बग्रहणं यस्य सम्यक् जातं तदा किं भवति, कविवर्णितपदार्थेन साकं स्वहृदयसादृश्यं सम्यक् भवति, स्वहृदयसंवादः भवति। तादृशसंवादः, संवादः नाम समानसादृश्यं, तत्समानता। स्वहृदयसंवादभाजः सहृदयाः। सत्यं कविवर्णितपदार्थस्य ग्रहणं सम्यक् कर्तव्यं। ग्रहणे क्रियमाणे चित्तं स्वच्छमावश्यकम्। काव्यग्रहणे स्वच्छं चित्तं कथमुत्पद्यते, काव्याभ्यासात् उत्पद्यते। तथा स्वच्छभूतं चित्तं कविवर्णितपदार्थः यः अस्ति तं सम्यक् गृह्णाति। तथा ग्रहणे कृते सति स्वहृदयसंवादः भवति। स्वहृदयेन साकं सम्यक् न मिलति चेत् संवादः नाम वस्तुतः उचितः शब्दः अस्ति सूटेबल्। सूटेबलिटी संवादः। संवादशब्दस्य एक्साक्ट् मीनिङ्ग् सूटेबलिटी। संवादभाजः, संवादभाक् संवादभाजः ते सहृदयाः भवन्ति। इदानीम् अस्माकं पुरस्तात् कश्चिदागत्य किमपि MBA टापिक् स्वीकृत्य बहु भाषणं करोति चेत् अस्माकं तत्र प्रवृत्तिः न भवति। अर्थात् विषयेन साकं हृदयसंवादः न भवति। संवादः नाम तथा अर्थः। सुटेबिलिटी भवेत् पूर्वं। हृदयं तद् गृहीतुं पूर्वं स्वप्रकृत्या एव समर्थं भवेत्। प्रकृतिरेव नास्ति न भवति।